धर्मक्षेत्रे कुरुक्षेत्रे समवेतयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय दृष्ट्वा तु पाण्डवानेकं व्योढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजवचनमब्रवीत् पश्चैतां पाण्डुपुत्राणामाचार्य महतीं चमूं व्योढं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र सूरा महेश्वासा भीमार्जुनसमायधि युधानो विराटश्च द्रुपदश्च महारथः दुष्टकेतुश्च कितानः काशीराजश्च बीजवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गाः युधामन्युश्च विक्रान्ता उत्तमौजश्च विद्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तदैव च अन्ये च बहवः सूरा मदद्दे तप्तजीविताः नानाशस्त्रप्रहराणः सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितम्